अस्य श्रीसूर्यसहस्रनामस्तोत्रस्य वेदव्यासऋषेः अनुष्टुप् छन्दः सविता देवता सर्वाभीष्टसिद्ध्यर्थे जपे विनियोगः ध्यानम् ध्येयः सदा सवितृमण्डलमध्यवर्ती नारायणः सरसिजासनः सन्निविष्टः केयूरवान् मकरकुण्डलवान् किरीटी हारी हिरण्मयवपुद्धृतशङ्खचक्रः स्तोत्रम् ॐ विश्वविद्विश्वजित्कर्ता विश्वात्मा विश्वतोमुखः विश्वेश्वरो विश्वयोनिर्नियतात्मा जितेन्द्रियः कालाश्रयन् कालकर्ता कालः कालनाशनः महायोगी महासिद्धे महात्मा सुमहाबलः प्रभुर्विभुर्भूतनाथो भूतात्मा भुवनेश्वरः भूतभव्यो भावितात्मा भूतान्तःकरणं शिवः शरण्यः कमलानन्दो
असङ्गगामी दिग्मां सुद्धर्मां सुदीप्तदीधितिः सहस्रदीधितिद्रत्न सहस्रां सुद्दिवाकरः गभस्तिमान् दीधितिमान् स्रग्वी मणिकुलद्युतिः भास्करः सुरकार्यज्ञः सर्वज्ञस्तीक्ष्णदीधितिः सुरज्येष्ठः सुरपतेर्बहुज्ञो वचसापतिः तेजोनिधिर्बृहत्तेजा बृहत्कीर्तिर्बृहस्पतिः अहिमानोचितो धीमानामुक्तः कीर्तिवर्धनः महावैद्यो गणपतिर्धनेशो गणनायकः तीव्रप्रतापनस्तापी तापनो विश्वतापनः कात्तस्वरो ऋषिकेशः पद्मानन्दोऽतिनन्दितः पद्मनाभो मृताहारः स्थितिमान् केतुमान्नवः अनाद्यन्तोच्युतो विश्वो विश्वामित्रो गुणैर्विराट् आमुक्तकवचो वाग्मी कञ्चुकी विश्वभावनः अनिमित्तगतिश्रेष्ठः शरण्यः सर्वतोमुखः विगाही वेणुरसः समायुक्तः समाक्रतुः धर्मकेतु धर्मरतिः संहत्ता संयमो यमः प्रणतातिहरो वायुः सिद्धकार्यो जनेश्वरः नभो विगाहनः सत्यः सवितात्मा मनोहरः हारी हरिर्हरो वायुर्ऋतुः कालानलद्युतिः सुखसेव्यो महातेजा जगतामेककारणम् महेन्द्रो विष्णुतस्तोत्रं स्तुतिहेतुः प्रभाकरः सहस्रकर आयुष्मान् अरोषः सुखदः सुखी व्याधिः सुखदः सौख्यं कल्याणः कलताम्बरः आरोग्यकारणं सिद्धिर्वृद्धिर्वृद्धिः बृहस्पतिः हिरण्यरेता आरोग्यं विद्वान् रत्नो बुधो महान् प्राणवान् धृतिमान् धर्मो घर्मकर्तारुचप्रदः सर्वप्रियः सर्वसः सर्वशत्रुविनाशनः प्रांशुर्विद्योतनोद्योतः सहस्रकिरणकृते केयोरीभूषणोद्भासी भासितो भासनो नलः शरण्यार्तिहरो होता खद्योतः खगसप्तमः सर्वद्योतो भवद्योतः सर्वद्युतिकरो मतः कल्याणः कल्याणकरः कल्यकल्यकरः कविः कल्याणकृत्कल्यवपुः सर्वकल्याणभाजनः शान्तिप्रियः प्रसन्नात्मा प्रशान्तः प्रसमप्रियः उदारकर्मा सुनयः सुवच्चावच्चसोज्ज्वलः वच्चस्वी वच्चसामीशस्त्रैलोक्येशो वशानुगः तेजस्वी सुयशावश्मी वर्णाध्यक्षो बलिप्रियः यशस्वी तेजो निलयस्तेजस्वी प्रकृतिस्थितः आकाशगस्येखगतिराशुगो गतिमान् खगः गोपते गृहदेवेशो गोमानेकप्रभञ्जनः जनिता प्रजनो जीवो दीपः सर्वप्रकाशकः सर्वसाक्षी योगनित्यो नभस्मानसुरान्तकः रक्षोज्ञो विघ्नशमनः किरीटी सुमनः प्रियः मरीचिमाली सुमतिः कृताभिख्यविशेषकः शिष्टाचारः शुभाचारः स्वचाराचारतत्परः मन्दारो माठरो वेणुक्षुधा पक्ष्मापतिर्गुरुः सुविशिष्टो विशिष्टात्मा विधेयो ज्ञानशोभनः महाश्वेतः प्रियो ज्ञेयः सामगो मोक्षदायकः सर्ववेदप्रगीतात्मा सर्ववेदलयो महान् वेदमूर्तिश्चतुर्वेदो वेदभृद्वेदपारगः क्रियावानसितो जिष्णुर्वरीयां सुरवरप्रदः व्रतचारी व्रतधरो लोकबन्धुरलं कृतः अलङ्काराक्षरो वेद्यो विद्यावान् विदिताशयः आकारो भूषणो भूष्यो भूष्णुर्भुवनपूजितः चक्रपाणिध्वजधरः सुरेशो लोकवत्सलः वाग्मिपतिर्महाबाहुः प्रकृतिर्विकृतिर्गुणः अन्धकारापः श्रेष्ठो युगावत्तो युगाधिकृत् अप्रमेयः सदा योगे निरहङ्कार ईश्वरः शुभप्रदः शुभशास्ता शुभकर्मा शुभप्रदः सत्यवान् श्रुतिमानुच्चैर्नकारो वृद्धितो नलः बलभृत्बलदो बन्धुर्मतिमान् बलिनां वरः अनङ्गो नागराजेन्द्रः पद्मयो
विश्वकर्मा महाशक्ति द्युतिरेशो विहङ्गमः विचक्षणो दक्ष इन्द्रः प्रत्यूषः प्रियदर्शनः अखिन्नो वेदनिलयो वेदविद्विदिताशयः प्रभाकरो जितरिपुः सुजनोरुणसारथिः गुणासी सुरतस्कन्दो महितोऽभिमतो गुरुः ग्रहराजो ग्रहपते ग्रहनक्षत्रमण्डलः भास्करः सततानन्दो नन्दनो नरवाहनः मङ्गलोऽथ मङ्गलवान् माङ्गल्यो मङ्गलावहः मङ्गल्यचारुचरितशीलः सर्वव्रतो व्रती चतुर्मुखः पद्ममाली भूतात्मा प्रणतार्तिः अकिञ्चनः सतामीशो निर्गुणो गुणवाञ्छुचिः सम्पूर्णः पुण्डरीकाक्षो विधेयो योगतत्परः सहस्रांशुः क्रतुमतिः सर्वज्ञः सुमतिः सुवाक् सुवाहनो मायदामा कृताहारो हरिप्रियः ब्रह्मा प्रचेताः प्रतितः प्रयतात्मा स्थिरात्मकः शतबिन्दुः शतमुखो गरीयाननलप्रभः धीरो महत्तरो विप्रः पुराणपुरुषोत्तमः विद्याराजाधिराजो हि विद्यावान् भूतितस्थितः अनित्यस्य वपुः श्रीमान् विपाप्मा बहुमङ्गलः स्वस्थितः सुरथः स्वर्णो मोक्षदो बलिके